हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरिः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरिः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। हरिः ॐ देवकी नंदनाय विद्महे वासुदेवाय धीमहि तन्नो कृष्णः प्रचोदयात्। हरिः ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। हरिः ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरिः ॐ वेदात्मने च विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। हरिः ॐ सहस्रनेत्राय विद्महे वज्रहस्ताय धीमहि तन्नो इन्द्रः प्रचोदयात्। हरिः ॐ जलबिम्बाय विद्महे नीलपुरुषाय धीमहि तन्नो वरुणः प्रचोदयात्। हरिः ॐ महाज्वालाय विद्महे अग्निमध्याय धीमहि तन्नो अग्निः प्रचोदयात्। हरिः ॐ पवनपुरुषाय विद्महे सहस्रमूर्तये च धीमहि तन्नो वायुः प्रचोदयात्। हरिः ॐ आकाशाय विद्महे नमो देवाय धीमहि तन्नो गगनं प्रचोदयात्। हरिः ॐ पृथ्वी देव्यै च विद्महे सहस्रमूर्तयै च धीमहि तन्नो पृथ्वी प्रचोदयात्। हरिः ॐ कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो देवी प्रचोदयात्। हरिः ॐ गिरिजायै च विद्महे शिवप्रियाय च धीमहि तन्नो गौरी प्रचोदयात्। हरिः ॐ महालक्ष्म्यै च विद्महे विष्णुप्रियाय धीमहि तन्नो लक्ष्मीः प्रचोदयात्। हरिः ॐ वागदेव्यै च विद्महे वीणावादिन्यै च धीमहि तन्नो सरस्वती प्रचोदयात्। हरिः ॐ महाकाल्यै च विद्महे श्मशानवासिन्यै च धीमहि तन्नो काली प्रचोदयात्। ॐ वृषभानुजायै विद्महे कृष्णप्रियाय धीमहि तन्नो
राधा प्रचोदयात्। हरिः ओम्। श्रीतुलस्यै च विद्महे विष्णुप्रियाय धीमहि तन्नो बृन्दा प्रचोदयात्। हरिः ओम्। जामदग्न्याय विद्महे महावीराय धीमहि तन्नो परशुरामः प्रचोदयात्।